ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఆగమార్థం తు దేవానాంగమనార్థం తు రక్షతాం కురు ఘంటారమం నిత్యం దేవతాహ్వానలాంఛనం కేశరక్షోహర శ్రీమాన్ సర్వాసురవినాశనః అనేన ఘంటామభ్యర్థమానజయత్తామనోహరం దేహో దేవాలయ ప్రోక్తో దేవో దేవసుదాశవः విజయజ్ఞానమాల్యం సోహం భావేన పూజయేత్. ఓం ఉత్తప్తోజ్వలకాంచనేన రచితం తుంగాంగరంగస్థలం శుద్ధస్ఫాటికవృత్తికా విలసై స్తంభైశ్చ హిమేష్వైः ద్వారైశ్చామరరత్నరాజహృదే శోభామహేమండితైः తత్రాజ్ఞైరవిచిత్రసంగ్రఫలై ప్రోద్భాసితైः స్వస్తికైः ఉత్తాజాలవిలంబ్రమంటపయుతైవిద్రైశ్చలోపానకైः నానారత్నబ్రహ్మదైశ్చ కలహైరత్నందశోభావకం మాణిక్యోజ్వలదీపదీప్తిశ్రీలక్ష్మీ విలాసాత్రం ధ్యాయేన్మంటపమృత్నేషు కలహై ఏవమిదం సాధకः మంటపం ధ్యాత్వా ద్వారపాలకపూజాం కరిష్యే. ఓం పూర్వద్వారే ద్వారశ్రీమహాధాత్రేర్మవిధాత్రేర్మः దక్షిణద్వారే ద్వారశ్రీమహ చందార్మः పుతందార్మः పశ్చిమద్వారే ద్వారశ్రీమహ ధ్వజార్మः విజయార్మः ఉత్తరద్వారే ద్వారశ్రీమహ శంఖనిధజైర్మः పుష్పనిధజైర్మः ద్వారపాలకపూజాం సమర్పయామి. ఓం హ్రీం బ్రహ్మాత్మాద్విషేషగురుపారంపర్యక్రమేణ స్వగురుపాదాం పుజం యావత్తావత్ ప్రణోమి. ఆద్రమంత్రస్య పృथिव्याः మేరుపృష్ఠ ఋషిः సుతలం ఛन्दः కూర్మో దేవత ఆధారశక్తికమలాసనాయ నమः. పృచ్ఛత్వయా దశాలోకా దేవిత్వం విష్ణునా ధృత పంచధారయమాన్ దేవి పవిత్రం గురుడాసనం కూర్మాసనాయ నమः. అపసర్పందు they భూతా ఏ భూతా భూమి సంస్థితాः ఏ భూతా విఘ్నకర్తారస్తేన శంభుర్వాజ్ర తీక్ష్ణతమష్టమహాకాజా కల్పాంతధానోపమ భైరవాయ నమస్తుభ్యమనుజ్ఞాన్ ధాతుమర్హసి అపక్రామందు భూతాత్యా సర్వేతే భూమిభారకాः సర్వేషాం విరోధేన బ్రహ్మకర్మ సమారభే. ఓం క్షం రం లం యం అస్త్రాయ ఫట్. ఓం గుంగురుభ్యో నమః గంగణపరజై నమః దుర్గాజీ నమః క్షం క్షేత్రమాలా నమః సరస్వతీ నమః పం పరమాత్మనే నమః. ప్రణవస్య పరబ్రహ్మ ఋషిः దేవీ గాయత్రీ ఛందः పరబ్రహ్మ పరమాత్మా దేవత ప్రాణాయామే వినియోగः. ఓం భూః ఓం భువः ఓం సువः ఓం మహ ఓం జనహంతవः ఓం సత్యం. ఓమాపో జ్యోతిర్హోం బ్రహ్మవోద్భవస్వరోం ఓం నమో నారాయణాయ గంగాద్యా సర్వతీర్థా సన్నిహితా సంతు శ్రీ గంగే శ్రీ భాగీరథి తచ్ఛంజోరావృణీమహే. గాతుం యజ్ఞాయ గాతుం యజ్ఞప్రజయమే స్వస్తిరస్నః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం భేషజం ఛన్నోऽस्तु ద్విపరే ఏషం చతుష్పరే. ఓం శాంతి శాంతి శాంతిः. ఆత్మశరీరశుద్ధిరస్తు కలశార్చనం కరిష్యే. గంగే చ యమునే చైవ గోదావరి సరస్వతి నర్మదే సింధు కావేరీ జలేస్మిన్ సన్నిధిం కురు. కలశదేవతాభ్యో నమః. ధ్యాన ఆవాహనాది షోడశోపచార పూజా సమర్పయామి. స్వదక్షిణదిగ్భాగే భూమౌ చతురస్రమండలం కృత్వా వ్యాపకమండలాయ నమః ఇతి సంపూజ్య ప్రక్షాళితమాధారం శంఖం నిధాయ ఓం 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 ఇది ప్రణవేన జలమాపూర్య శంఖాయ నమః చక్రాయ నమః శం నరషీ భవ శం అమృతీ భవ శంఖం చంద్రార్కరహిరత్నం మధ్యే ప్రణదేవత పృష్ఠే ప్రజాపతిస్తత్ర అగ్రే గంగా సరస్వతి పాంచజన్యాయ పద్మగర్భాయ ధీమహి తన్న శంఖ ప్రచోదయాత్ పాంచజన్యాయ పద్మగర్భాయ ధీమహి తన్న శంఖ ప్రచోదయాత్ పాంచజన్యాయ పద్మగర్భాయ ధీమహి తన్న శంఖ ప్రచోదయాత్. శంఖతీర్థం కలశోదకే గణ్యం నిక్షిప్య దేవస్య మూర్ధ్యస్త్రిః ప్రోక్ష్య పూజోపకరణం సంప్రోక్ష్య ఆత్మానం ప్రోక్ష్య శంఖమధ్యస్థితం భ్రాపితం కేశవోపరి అంగలగ్నం మనుష్యాణాం బ్రహ్మహత్యాయుతం దహేత్. ఆత్మనే నమః అంతరాత్మనే పరమాత్మనే నమః. గంధపుష్పాక్షతధూపదీపనైవేద్య నమస్కారాది సర్వోపచార పూజా సమర్పయామి. భో దీపదేవి రూపస్థం కర్మసాక్షి విఘ్నకృత యావత్ కర్మ సమాప్తి స్యాత్ తావత్ త్వం సూత్రో భవ. దీపాధారయంత్రా నమః మహాలక్ష్మీ నమః. షోడశోపచార పూజా సమర్పయామి. కరిష్యమాణ కర్మణः నిర్విఘ్నేన పరిమాప్త్యర్థం శ్రీ మహాగణపతి ప్రసాదసిద్ధ్యర్థం మహాగణపతి పూజాం కరిష్యే. ते పూర్వాక్షరాన్ గృహీత్వా గణపతిం ధ్యాయేత్. ఓం గణానాం గణపతికుం భవామహే కవిం గభీరముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నో దివశీర్ధాదనం. ఓం భూర్భువస్వరోం శ్రీమన్మహాగణాధీశ్వరం ఆవాహయామి. ఆవాహిత మహాగణాధీశ్వరాయ నమః. ధ్యానం సమర్పయామి, ఆవాహనం సమర్పయామి, పాద్యం సమర్పయామి, అర్ఘ్యం సమర్పయామి, ఆచమనీయం సమర్పయామి, స్నానం సమర్పయామి, వస్త్రం సమర్పయామి, ఉపవీతం సమర్పయామి, ఆవరణం సమర్పయామి, గంధపుష్పాక్షరాన్ సమర్పయామి. నామపూజాం కరిష్యే. ఓం సుముఖాయ నమః, ఏకదంతాయ నమః, కపిలాయ నమః, గజకర్ణకాయ నమః, లంబోదరాయ నమః, వికటాయ నమః, విఘ్నరాజాయ నమః, గణాధిపాయ నమః, ధూమ్రకేతవే నమః, గణాధ్యక్షాయ నమః, ఫాలచంద్రాయ నమః, గజాననాయ నమః, మహాగణపతయే నమః. ద్వాదశనామ పూజాం సమర్పయామి. వనస్పతిరసోత్పన్నో గంధాగ్ర్యో ధూపోత్తమः ఆఘ్రేయస్రవదేవానాం ధూపోయం ప్రతిగృహ్యతాం. ధూపమాఘ్రాపయామి. వనస్పతిరసోత్పన్నో గంధాగ్ర్యో ధూపోత్తమः ఆఘ్రేయస్రవదేవానాం ధూపోయం ప్రతిగృహ్యతాం. ధూపమాఘ్రాపయామి. సాధ్యం త్రివత్సంయుక్తం మంజనాజోజితం మయా దీపం గ్రహాణ దేవేశ త్రైలోక్యతిమిరాపः దీపం దర్శయామి. నైవేద్యార్థే विश्वामित्र ऋषिः गायत्री छन्दस्विता देवता तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अमृती भव। रतन्त्वास्यैरपरिषिञ्चामि महागणपतये नैवेद्यार्थे इदं कदलीफलं महानैवेद्यं निवेदयामि। तत्सदमस्तु अमृतो वस्त्रमसि स्वाहा। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, दानाय स्वाहा, अपानाय स्वाहा। ॐ ब्रह्मणे स्वाहा। कृपया परिहृह्यतां मध्ये मध्ये अमृतपानीयं समर्पयामि। समर्पित कदलीफलं च महानैवेद्यं विसर्जयामि। तृप्तिरस्तु। नीराजने विनियोगः। नीराजनार्थे पुष्पाक्षरां समर्पयामि। सकलाराधनैश्वर्पितमस्तु। क्षेत्रस्यादिविदं प्रार्थयेत्। ॐ क्षेत्रस्य पतिना व्यगं हितेने विजयामसि गामश्वं बोषयत्नासुरो वृणादिकृषे क्षेत्रबालाय नमः। वास्तोऽष्पदे प्रतिजानी ह्यस्मान् स्वावेशो अनभीवो भवानः यत्तेवहे प्रसिदन्नोजुरस्वसन्न एधिद्विपदे चतुष्पदे अमीवः वास्तोऽष्पदे विश्वारूपाण्याविशन् सखा सुषेव एदिनः। गणपतिक्षेत्रबालवास्तोष्पद्भ्यां नमः। प्रार्थयामि नमस्करोमि। समस्तकार्यं निर्विघ्नं कुरु। ॐ सुमुखश्रीकरंश्चाकपिलोकजगर्णकः लम्बोदरश्च विकटो विघ्ननारो गणाधिपः धूम्रकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः। द्वादशीतानि नामानि यः पुटेषु शृणुयादपि विद्यारम्भे विवाहे प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे। ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोः दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनषकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादिषष्ठिसंवत्सराणां मध्ये क्रोधिनां संवत्सरस्य उत्तरायणे ग्रीष्मऋतौ दक्षिणायने ग्रीष्मऋतौ आषाढमासे कृष्णपक्षे अद्य तृतीयायां चतुर्थ्यायां तिथौ वासरस्तु सौम्यवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीं तनमनुष्ये जन्म विशेषं प्राप्तवतोः लोकेशनामधेयस्य उत्तराषाढानक्षत्रे मकरराशौ जातस्य शिल्पा लोकेशनाम्न्याः पूर्वाभाद्रानक्षत्रे कुम्भराशौ जातायाः दीक्षितनामधेयस्य पूर्वाषाढानक्षत्रे पूर्वाभाद्रानक्षत्रे मीनराशौ जातस्य चरितनामधेयस्य अश्विनीनक्षत्रे मेषराशौ जातस्य लिङ्गप्प गुरुपादप्प मण्कूर्नामधेयस्य भरणीनक्षत्रे मेषराशौ जातायाः गिरीशनामधेयस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य धनिष्ठानक्षत्रे मकरराशौ जातस्य सर्वेषां सह कुटुम्बस्य क्षेमस्थैर्यवीर्य अभय आयुरारोग्य ऐश्वर्यावृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधबलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थम् विशेषतः सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्कायकर्मभिः कामा काम क्रोधा क्रोध लोभा लोभ मोह मदमत्सरैः मात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्या सुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रहवृक्षच्छेदधान्यरौप्यपरुस्तेजशूद्रप्रेष्यत्व अन्तहीनसख्यसुतत्यागदारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषणक्षेत्रहरणादि आततायित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादिविशुद्धभक्षणनिमित्तानां दारकस्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मकश्रीरुद्रप्रसादसिद्ध्यर्थं। शरीरे वर्तमान समस्त रोगपीठ परिहार द्वारा क्षिप्र आरोग्य सिद्ध्यर्थम इष्टदेवता कुलदेवता पूर्णानुग्रह पूर्ण प्रसार सिद्ध्यर्थम प्रसादेन करिष्यमाण कर्मणः अतिशय फल सिद्ध्यर्थम परेः कृत क्रियमाण करिष्यमाण सकल मंत्र तंत्र यंत्र औषध विषचूर्ण प्रयोग कृत्याजनित सकल उपद्रव शान्त्यर्थम आध्यात्मिक आदिदैविक आदिभौतिक नवधमजनित तापत्रय निवृत्त्यर्थम गृहे वसतां द्विपदां चतुष्पदां च निरोग्य शदायुष्य सिद्ध्यर्थम पुत्र पौत्र धन धान्य तेजो लक्ष्म्यादि सकल संपत् समृद्ध्यर्थम श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थम श्री बसवेश्वर क्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्री बसवेश्वरस्य पूर्ण अनुग्रह प्रसार सिद्ध्यर्थं श्री परमेश्वर प्रीत्यर्थम अतिरुद्र महायाग महाप्रायश्चित्त मंगल शिवाराधनं कर्म करिष्ये आचार द्वारा कारयिष्ये निर्विघ्नेन परिसमाप्त्यर्थं गणपति प्रार्थना वेदोक्त गणपति प्रार्थना करिष्ये। ओम भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्त्रीरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराजीकरन्ताय विघ्ननाशने शिवसुदाय श्रीवरदमूर्तये नमः। महागणाधीश्वराय नमः। ओम नमो हिरण्यबाहवेसे नान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय ऋषिमते पथीनां पतये नमो नमो बभ्रुषाय दिव्याधिनेन्नादां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भुवस्य हेत्वे जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूतायाहञ्चायवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजारकक्षाणां पतये नमो नमो भुवन्तये वारिवस्तुदानौषधीनां पतये नमो नमः उच्चैर्घोषायाक्रन्दजते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो निचेरवे प्रजनायारण्यानां पतये नमो नमः श्रीकाविभ्यो जिघागुंसुभ्यो मुष्टदां पतये नमो नमो शिवभ्यो नक्तञ्जरद्भ्यः प्रगन्तानां पतये नमो नमः उष्णीषिणे गिरिचराजकुलुञ्चानां पतये नमो नमः इषुमद्भ्यो दन्नाविभ्यश्च वो नमो नमः आतन्दानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यश्च गुंहतेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभृभ्यो दण्डकृद्भ्यश्च वो नमो नमो मृगजुभ्यश्च निभ्यश्च वो नमो नमः सभ्यश्च वो नमः नम आव्याधिनीभ्यो विधिभ्यश्च वो नमो नमः उगणाभ्यश्च गृह्णेभ्यश्च वो नमो नमो वृक्षेभ्यो स्वरिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो रूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शुभ्यो दण्डकृद्भ्यश्च वो नमो नमो मृगजुभ्यश्च वो नमो नमः सभ्यश्च पतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवविष्टाय च नमो मीधुस्तमाय च सुबले च नमो ह्रस्वाय च। वामनाय च नमो बृहते च परशीजुषे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नम आसवे चादिनाय च नमः शीघ्रिजाय च तेभ्याय च नम ऊर्जाय च वस्तुञ्जाय च नमः स्रोतस्याय च दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परदाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च अपसाम्याय च नमो वन्याय च कक्ष्याय च नमः श्रमाय च प्रतिश्रमाय च नमः आशुषेणाय च आसुरथाय च नमः शूराय चावभिन्नते च नमो पर्मिणे च वरूथिने च नमो बिल्बिने च कपतिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निसंजने तेषु विमते च नमस्तीक्ष्णे च वेतायुधने च नमः स्वायुधाय च सुधन्वने च नमः सृष्ट्याय च वत्स्याय च नमः काच्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वृषाय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नम एभ्यजाय चार्त्याय च नमो वात्याय च रेष्मिजाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः सिंहाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भुवे च वजो भुवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः तीर्थ्याय च भूल्याय च नमः पार्याय च पार्याय च नमः सुतरणाय चोत्तरणाय च नमः आपार्याय च लाभ्याय च नमः शिष्याय च हेन्याय च नमः श्रीकृत्याय च प्रवाह्याय च नम इरण्याय च प्रवत्स्याय च नमः श्रीगंशिलाय दक्षिणाय च नमः कवर्धने च पुलस्पदे च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेष्ठ्याय च नमः काक्ष्याय च गह्वरेष्ठाय च नमो अक्षरय्याय च निवेष्ठ्याय च नमः पाकुं दिव्याय च रदस्याय च नमः सत्याय च हरित्याय च नमो लोप्याय च लोप्याय च नमः ऊर्जाय च भूम्याय च नमः पर्ण्याय च वर्णहृद्याय च नमोपगुरबाणाय च विघ्नते च नम आक्षिरते च प्रक्षिरते च नमो पक्षिरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो नृत्येभ्यो नम आनिर्हतेभ्यो नम आमीकेभ्यः। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहस्राणि सहस्रदामासवोत्सवहेतुः सासामीशानो भगवः पराधीनामुखाकृति सहस्राणि सहस्रशोजे रुद्रारिभूम्यां येषां सहस्रजोदने धन्वादिमति। ॐ भूर्भुवस्वरों सदृक्साङ्गसायुधमाहरवरिदारकृतालङ्कारबोधश्री साम्बसदाशमूर्तरे नमः। ॐ भूर्भुवस्वरों आवाहयामि आवाहित साम्बसदाशमूर्तरे नमः। ध्यानं समर्पयामि, आवाहनं समर्पयामि, पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, स्नानं करिष्ये। ॐ नमो भगवते रुद्राय। हरिः ॐ नमस्ते रुद्रमन्यव उदोदयिषवे नमः। नमस्ते अस्तधन्वने बाहुभ्यां ते नमः। यात इह शिवतमाशिवं बभूव तेतरोः शिवाशरव्याजातवपजातो रुद्रुणजा याते रुद्रशिवा तनूरसौरापापकाशिनी गजानस्नुवासं तवजागिरिशं ताभिचाकषेः यामिषुं गिरिशं सहस्रेण पुरुषस्तवे शिवाङ्गिरिप्रदां कुरुमाशिकं ते स्पृशं जगत् शिवे रवतसा त्वा गिरीशाच्छावदामसि तथा नः सर्वमिद्यकरयक्ष्मकं सुमना असत् अध्यपोददधि वक्ता प्रथमो दैव्योऽभिषक् हेयस्य सर्वान् ब्रह्मजं सर्वा अश्वजातिधान्तः असौ यस्ताम्रो अरुण उत बभ्रुसुमङ्गलः एते मां रुद्राभितो दिक्षुषुदा सहस्रशो वै साधुं धीमहे। असौ योपसर्पदनीलग्रीवो विलोहितः उदयनं गोपा अदशन्नदशन्नुदहार्यः उदयनं विश्वाभूतादबलस्तोर्वजातरः भो अस्मैर्देवाय साक्षाद्विदुरे असोदे अस्त्वारोहन्तेभ्यो ब्रह्मणः प्रपञ्चधन्वरस्तदशचोरायोऽद्यां धास्तुसहस्रपरस्परमता भगवोपा अवतत्सहस्राक्षरवेदे मुखाजुवोरत्मनाभव सदाशिवाय महादेवाय नमः। ॐ जीवते पथीनां हृदय नमो नमो वज्रजार्यव्याधिनेन्दानां पतजे नमो नमो रोहिताय स्थपतजे वृक्षाणां हृदय नमो नमो। मन्त्रिणे वारिजातक्षाकाम्प्रतेर्मोर्मोभुवन्ते वारिवस्त्राजौषधीनां प्रतेर्मोर्म उच्चैर्घोषाजाक्रन्दते पत्नीनां प्रतेर्मोर्मसप्तवीताय धावतेस्वनां प्रते नमः। नमः मानाय व्याधिन व्याधिनीनां प्रतेर्मोर्म सुकुभाय निषङ्गिणे सेनानां प्रतेर्मोर्मो निषङ्गिण ईशुधिमते वत्सनानां प्रतेर्मोर्मो वृन्दते प्रविन्दते प्रतेर्मोर्मो निचेरवे परिचराजारण्यानां प्रतेर्मोर्मस्त्रिकादिभ्यो दिघाकं बुद्धो वत्सदां प्रतेर्मोर्मोचमभ्यो नक्तञ्जरभ्यः प्रगन्तानां प्रतेर्मोर्म उष्णीषिणे कृतराजकुलुञ्चानां प्रतेर्मोर्म इषवभ्यो तन्वादिभ्यस्तवो नमो नमः। आतन्वानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः। आयच्छद्भ्यो विसृजभ्यस्तवो नमो नमोऽस्यभ्यो विद्युद्भ्यश्च वो नमो नमः। आसीनेभ्यस्तदानेभ्यश्च वो नमो नमः। सुभद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः। सभाभ्यः समाभृभ्यश्च वो नमो नमो। अश्वेभ्यो सुपतिभ्यश्च वो नमः। नम आव्याधिनेभ्यो विद्वेभ्यश्च वो नमो नमो। गुणाभ्यश्च महेभ्यश्च वो नमो नमो। वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो। व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो। गणेभ्यो गणपतिभ्यश्च वो नमो नमो। रूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो। महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो। ऋतुभ्यो ऋतेभ्यश्च वो नमो नमो। रथेभ्यो रथपतिभ्यश्च वो नमो नमः। सेनाभ्यश्चेनाभ्यश्च वो नमो नमः। क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः। सक्षभ्यो रथकारेभ्यश्च वो नमो नमः। स्नानेभ्यः सम्मानेभ्यश्च वो नमो नमः। पुण्यश्चेभ्यो निषादेभ्यश्च वो नमो नमः। ईशोकृभ्यो धर्मकृभ्यश्च वो नमो नमो। मृगजुभ्यश्च वो नमो नमः। स्वभ्यश्चपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने तद्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्तने च नमो गिरिशाय च शिथितिष्ठाय च नमो मीठस्माय च सुपदे च नमो अह्रस्वाय च वामनाय च नमो बृहते च वरशीयसे च नमो वृद्धाय च संवृद्धने च नमो प्रियाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्जाय च संज्ञाय च नमः स्रोतस्याय च तद्दीक्षाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वदाय च वरदाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्द्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुसेनाय च आसुरथाय च नमः शूराय च वसन्ते च नमो वृन्दिने च वरोषिणे च नमो बिल्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्टवे च प्रमृताय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च देवते च नमस्तीक्ष्णे च वेदायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काक्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कूप्याय च वृत्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः एभ्यजाय च तात्याय च नमो वात्याय च रेष्मिजाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च नमः सुरपते च नमः उग्राय च धीवाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हन्विषे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे नमो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाज्याय च नमः शिष्याय च हेम्याय च नमः श्रीकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः श्रीगुंकुलाय च दक्षिणाय च नमः कपर्दिने च पुलस्ते च नमो गोष्ठ्याय च जस्याय च नमः सत्याय च गेह्याय च नमः कात्याय च जह्वरेष्ठाय च नमो हृदयाय च नमः च नमः पादं दिव्याय च तदस्याय च नमः शिष्याय च हर्त्याय च नमो लोप्याय च लोप्याय च नमः ऊर्जाय च सौर्याय च नमः पर्ण्याय च पर्णसद्याय च नमो बहुरमाणाय च विघ्नते च नमः आक्षिरते च प्रक्षिरते च नमो वस्त्रिकेभ्यो देवानागं हृदयेभ्यो नमो क्षीणकेभ्यो नमो किन्मुखेभ्यो नम आनिर्हतेभ्यो नम आमीयुक्तेभ्यः। द्रापे अन्धसत्पते दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां आभेर्नारोपो येषां किञ्चिदावोत् या ते रुद्रशिवा ततो शिवा स्वाहा भेषति शिवा रुद्रस्वभेषदेवजानोपदीपते शिवागुं रुद्राय तपसे प्रत्ने क्षरद्वीराज प्रभरामहे पतिं यथा नश्चमसद्विपदे चतुस्त्रैरुष्टं पुष्टङ्ग्रामे अस्मिन्नरातुरं क्रीडानो रुद्रोदरो वयस्क्षरद्वीराजमसाधेमते यच्छन्दजोस्तमरुणाजते पिता पितस्यामतवरुद्रप्रणीतौ मानो महान्तपुतमानो अर्भकं मानोक्षन्तपुतमानोक्षितं। मानोपधे सुतरम्बोतवातरं प्रजावानः सर्वोर्ग्रदेवः मानस्तोकेतन देवान आयुषिमानोगोसुमानस्तेषुदैवः वीरान्मानोरुद्रभावितोपधेरसन्तोर्मसाधेवते आरात्ते गोघ्नपतपूरुषघ्ने क्षत्रिराजसुन्दमस्ते ते अस्तु रक्षा च नो अधिगदेव गृह्यधाचनस्तुमयुक्तद्विरहाः सुहिस्तुदङ्गर्तहृदं युवानं मृगन्नभीमवहत्तमुग्रं ऋणाजरुद्रैरुद्रस्तमानो अन्यन्ते अस्मन्निपवन्ति परिणोरुद्रस्य हेतृगुणक्वरित्रेषस्योन्मत्रसायोः अवस्थितामघबद्धस्तनस्त्वमेभ्यस्तोकाय धनजाजरुडया नीडुष्टमसिपतमशिवोऽनुस्मनाभव परमे वृक्षायुधं विषादकृत्युन्मसाद आचरतिनाकं बिभ्रदाकहि विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगं हेतजोऽन्यवस्मन्निपवन्दिताः सहस्राणि सहस्रधा बाहुवोस्तवहेतजः तासामीशानो भगवः पराधीनामुखाकृति सहस्राणि सहस्रशोजे रुद्रादिभूम्याम् एषां सहस्रजोदनेर्धन्वात्मसि अस्मिन् महत्यरणवे अन्तरिक्षे भवाधि नीलग्रीवाक्षिण्ठा अश्रुवाधाक्षमात्राः नीलग्रीवाक्षिण्ठादिवं रुद्रा उपस्थिताः ये वृक्षे नीलग्रीवाविलोहिताः ये भूतानामधिवरदो विशिखाः सख्यवर्धिनः ये अन्ये विद्यन्ति पात्रे ये तथामृतदक्षिणैनप्रदाज्युतः ये तीर्थानि प्रदरन्धगावन्तोर्शङ्करः एतां दक्षभूयां सप्तविशोरुद्रान्तस्थिरे तेषां सहस्रयोधन्वादमसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्ये सामन्वातो परसविधोत्तेभ्यो दशप्ता ते दशदक्षिणादशत्रे ते दशो ते दशोर्वास्तेभ्यो नमस्ते नो मृडयन्तु तेजं विष्णोदस्तनोद्वेष्टनं गोदम्भेर्धानी त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् एते सहस्रवजं वाचामृत्योमन्त्रायन्त्रे तान् यज्ञस्य वानिरासर्वानवेदामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय विष्णवे मृत्युं मे पाहि सदाशिवों। हर नमः पार्वती पतये हर हर महादेव। महाभिषेकस्नानं समर्पयामि, वस्त्रं समर्पयामि, उपवीतं समर्पयामि, आभरणं समर्पयामि, गन्धान् समर्पयामि, अक्षतान् समर्पयामि, पुष्पाणि समर्पयामि। नमः पूजां करिष्ये। ॐ वामायीमः ज्येष्ठायीमः रौद्रीर्मः कालीर्मः बलविकलनीर्मः बलविकलनीर्मः बलप्रवचनीर्मः मनोन्मन्नीर्मः अवशिष्टपूजां समर्पयामि। ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः। सुवर्णपीठं कल्पयामि। स्वात्मसमस्तवदं शुद्धं त्वामद्य परमेश्वरा अरण्याविभव्यासं मूर्त्यामावाहयाम्यहम्। ॐ भूर्भुवस्वरों सशक्तिसान्यसायुधवाहन सपरिवार सर्वालङ्कारभूतश्रीताम्रदाचमूर्तये नमः। ॐ भूर्भुवस्वरों आवाहयामि। आवाहितो भव संस्थापितो भव संहितो भव निरुद्धो भव अपकुण्ठितो भव अमृतीर्णो भव व्याप्तो भव प्रसन्नवरदो भव क्षमस्वासान्निध्यं गुरु। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। इदमर्घ्यमिदमर्घ्यं वामदेवऋषेवं कृष्णः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिकुठारं मृगभजवरोत्प्रसन्नो महेशः नानालङ्कारदीप्तं सरसिजनरयो व्याघ्रतन्मात्रवासाः येयो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः यक्षः कोटीरकोटीघटितधुनिरोत्तिष्कलोत्तुङ्गमौलिः। ॐ नमः। लं पृथिव्यात्मैर्मगन्धं प्यामि आकाशात्रे महापुष्पं वायुवात्रे महाधूपं प्यामि समुद्रात्रे महानिवेद्यं प्यामि संसोमात्मने ताम्बूलं समर्पयामि। गन्धारविन्दोपधारितं पूज्य सकलाराधनैः स्वर्चितमस्तु। द्वादशनां पूजां करिष्ये। ॐ महादेवाय नमः, महेश्वराय नमः, शङ्कराय नमः, ऋषभध्वजाय नमः, कृत्तिवासने नमः, रामाङ्गनाशनाय नमः, देवदेवेशाय नमः, श्रीकण्ठाय नमः, हराय नमः, पार्वतीपतये नमः, रुद्राय नमः, शिवाय नमः। द्वादशनामपूजां समर्पयामि। ॐ महागणाधीश्वराय नमः, श्रीसाम्प्रदाशरुद्रामध्यान्मावाहं वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्माग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि। साज्यं त्रिवत्संयुक्तं निहायोजितं मया दीपं ग्रहाण देवेश त्रैलोक्यविनापः दीपं दर्शयामि। नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्सविदा देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमिः धियो यो नः प्रचोदयात्। ठं अमृती भव सत्यं त्वर्तेन हृदन्त्वास्तेन प्रशंसामि। महागणाधीश्वराय नमः, साम्बसदाचमरुद्राय रुद्राय नमः। नैवेद्यार्थे इदं नालिकेरखण्डं च कदलीफलं च महानैवेद्यं निवेदयामि। तत्सदमृतमस्तु अमृतोपस्रवसै स्वाहा। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ओम समानाय स्वाहा। ओम ब्रह्मणे स्वाहा। कृपया प्रेरक्षितां मध्येभ्यमृतमानीयं समर्पयामि। साम्ब सदाशिवरुद्राय नमः। महागणाधीश्वराय नमः। समर्पितनालिकेरण्यं च कदलीफलं च महानैवेद्यं विसर्जयामि। तृप्तिरस्तु। अधिक पुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने नियोगः। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय नमो नमः। भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमो नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो भवान्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो रुद्ररूपेभ्यः तत्पुरुषाय महादेवाय तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरसर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवोम्। रुद्राय नमः। भगव्यो सामेति एकधा ब्रह्मणोदारति एकधैव यजमानादित्यो ॐ ध्रुवं देवो बृहस्पतिः ध्रुवं आस्तं ध्रुवम्। अश्वतश्चक्षुरुवविश्वतोमुखोविश्वोहस्पतिरस्मात् सम्भाभ्यान्तपरिसम्परत्रैर्व्यावा पृथिवीगमगं देव एकः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निबाणाय कालाग्निरुद्राय नीलकण्ठाय गुरवे सदाशिवाय शङ्कराय श्रीमहादेवाय नमः। ॐ चन्द्रात्मं पूर्णं दधाति भव्यो समानीति एकधा ब्रह्मणोवहरति एकधैव यजमान आयुष्वेदो दधाति वेदोक्तकर्पूर मङ्गलनीराजदीपं दर्शयामि रक्षां धारयामि। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्त्रं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः शीर्षादनं श्रीविघ्नेश्वराय नमः। सोमो वा एतस्य राज्यमादत्ते यो राजासन्द्राज्यो वासो मे रजते देवसुवामेतानि हवीगुंसि भवन्ति एतावन्तो वै देवानागुं सवाः स एवास्मै सवानं मृदच्छन्ति स एनं पुनस्वन्ते राज्याय देवसूराजा भवति। बहुग्वै बह्वश्वाजी बह्वजाविकाजी बहुव्रीहिजवाजी बहुमासुलाजी बहुहिरञ्जाजी बहुवस्तिकाजी बहुदातपूरुषाजी रुजवत्ती पुष्टिमत्ती बहुराजस्पोषाजी राजा आसु। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। यो वेदादौ स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतलेनस्य यः परः स महेश्वरः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि धर्मान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्मात्म पापात्मा पापसंभवः त्राहि मां कृपया देवशरणागतवत्सल। प्रदक्षिणमस्कारादि सर्वोपचारपूजाः समर्पयामि। पश्चात् प्रसन्नपूजां करिष्ये। ॐ महादेवाय नमः, महेश्वराय नमः, शङ्कराय नमः, वृषभध्वजाय नमः, कृत्तिवासने नमः, कामाङ्गनासनाय नमः, देवदेवेशाय नमः, श्रीकण्ठाय नमः, हराय नमः, पार्वतीपतये नमः, रुद्राय नमः, शिवाय नमः। प्रसन्नपूजां समर्पयामि। प्रसन्नार्घ्यं समर्पयामि। सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजगन्नकाय नमः, लम्बोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, गणाधिपाय नमः, धूम्रकेतवे नमः, गणाध्यक्षाय नमः, भालचन्द्राय नमः, गजाननाय नमः, महागणपतये नमः। प्रसन्नपूजां समर्पयामि। प्रसन्नार्घ्यं समर्पयामि। यस्य स्मृत्यादरामुक्त्या पूजादिक्रियादिषु विवरं सम्पूर्णतां वन्दे तमच्युताम्। इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुहृत्यवस्थासु मनसो मनसा वाचा कर्मणा हस्ताभ्यां पद्भ्यामुदरेण शश्च यत्श्रुतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवाय समर्पयामि। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां वेधां यशःप्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं धैर्यमारोग्यं देहि मे परमेश्वर। ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्थामदानिषकं श्रीषद्विश्वे देवाः सूक्तमाजः पृथिवीमातर्मामाहिंसेर्मधुमनिष्ये। मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं वा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।